दुर्गा सप्तशती देवी महात्म्यम अथ पंचमोऽध्यायः। ओम अस्य पुत्रचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्ठित छन्दः भीमाशक्तिः ब्राह्मणी बीजं सूर्यसत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम्। ओम घंटाशूलगलानि शंखमुसले चक्रं धनुस्सायकं हस्ताब्जैर्दधति घनान्तविलसत् सीतां सुतुल्यप्रभां गौरीदेहसमुद्भवां सुजगताम् आधारभूतां महा पूर्वाम् अत्र सरस्वतीमनुवजे शुम्भादिदैत्यादिने। ओम क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च हुतामदबलाश्रयात् अवेगसूर्यतां तद्वत् अधिकारं तथैन्दवम् कौरवयाम्यं च चक्राकेवलनश्च च तावेव पवनर्दिं च चक्रतुर्वह्निकर्म च ततो देवा विनिर्दूता पृष्ठराज्या पराजिताः राजकाराश्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्य पराजितां तयास्माकं वरो दत्तो यथा पशुस्मृता किल भवतां नाशयिष्यामि तत्क्षणात् परमात्र इति कृत्वा मतिं देव हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतिष्ठुः देवाऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै जनतास्मतां रौद्रायै नमो नित्यायै गौर्यै दात्रे नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्मी सर्वाण्यै च नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै साते तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्येद्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमो नमः या देवी सर्वभूतेषु सुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमः। इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेश्वरा भूतेषु सर्वं तस्यै व्याप्ति देव्यै नमो नमः। स्थितिरूपेण या कृष्णम् एतत् व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः। सुतासुरै पूर्वमभीश संश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा न शुभहेतुरीश्वरी शुभानि भद्राणि दिवन्ति सापदः। या साम्प्रतं चोदक दैत्यतापितैः अस्माभिरीशात् सुरैः नमस्यते। या च स्मृता तत्क्षणमेव अन्तिनः सर्वापदो भक्ति विनम्रमूर्तिभिः। ऋषिरुवाच एवं समाधियुक्तानां देवानां तत्र पार्वती स्नातुमभ्यायोतो ये जातनव्यानृतनन्दन। सा ब्रवीत्तान् सुरान् सुब्रूः भवद्भिः श्रूयते प्रका शरीरकोशतस्याः समुद्भूता ब्रवीत् शिवा स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समरे निशुम्भेन पराजितैः शरीरकोशात् यत्तस्याः कौशिकेषु समस्तेषु ततो लोकेषु गीयते। तस्यां मुनिगतायां तु कृष्णाभूषापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया। ततो अम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च मृत्यो शुम्भनिशुम्भयोः ताभ्यां शुम्भाय साक्षात् अतीव सुमनोहर। कात्यास्ते श्रीमहाराज दासयन्ति हिमाचलं नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमं न्यायतां चापि देवी गृह्यतां च सुरेश्वर। श्रीरत्नमतिसार्वाङ्गी द्योतयन्ति दिशस्पृशा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति। यानि रत्नानि मनयो यदा स्वादीनि वै प्रभो त्रैलोक्येषु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावत समानीतो गजरत्नं पुरन्दरात् पारिजाततरुस्सायं तथैवोत्सैषवाहयः। विमानम् अंशयुक्तम् एतत् तिष्ठति तेङ्गणे रत्नभूतनुगानीतं यदा वेदसोद्भुतम्। विधिरेश महापत्नः समानीतो किञ्जल्किनीं ददौ चाब्धिर्मालाम् अम्लानपङ्कजां छत्रं ते वर्षे काञ्चन स्रावितिष्ठति। छटायं चन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्कान्तिता नाम शक्तिविशत्तया हृता। पाठसलिलराज्यस्य भ्रातुस्तव परिग्रहे विशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः। तद्विरपि ददौ तुभ्यम् अग्निशौचे च वाससि। एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते श्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। श्रीरुवाच निशङ्केति वचः शुम्भः सकदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं ऊतं देव्या महासुरम् इति चेति स वक्तव्या
सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलो देशेऽपि शोभने सा देवी तां ततः प्राह चक्ष्णं मधुरया गिरा दूत उवाच देवी दैत्येश्वर शुम्भ त्रैलोक्ये परमेश्वरः दूतो वन्द्रेषितस्तेन तत्सकाशमिहागतः अद्यागत्ताज्ञ सर्वासु यच्छदा देवयोनिषु सृजिता किल दैत्यादिः स यदावसिंशत् मम त्रैलोक्यमखिलं मम देवावसानुगाः यज्ञभागानगं सर्वान् उपासनामि पृथक् पृथक् त्रैलोके वररत्नानि मम वस्यान्यशेषतः तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनं सूर्योदमतनोद्भूतम् अश्वरत्नं ममामरैः उच्चैः श्रवससव्यं तत् प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु देवेषु रजेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने श्रीरत्नभूतां तां देवी लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यथो रत्नभुजो वयं मां वा ममानुजं वापि विशुम्भमुरुविक्रमं भगत्तं सञ्चलापाङ्गी रत्नभूता शिवयतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतत् बुद्ध्या समालोच्य मत्परिग्रहतां भज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा एदं धार्यते जगत् देव्युवाच सत्यमुक्तं तया नात्र मिथ्या किञ्चित् तयोदितं त्रैलोक्याधिपति शुम्भो विशुम्भश्चापि तादृशः किं तत्र यत् प्रतिज्ञातं मिथ्या तत्क्रियते कथं क्रियतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र विशुम्भो वा ममासुरः मां जित्वा किं शिरेणात्र पाणिं कृध्नातु मे लघु दूत उवाच अवलिप्तासि नैवं त्वं देवी ब्रूहि ममामृतः त्रैलोकेकः अपमांसुश्चेत् अग्रे शुम्भयोः अन्येषामपि दैत्यानां सर्वे देवान् वैधि कृष्णनिशं देवी किं पुनः श्रीत्वमैशिका इन्द्राद्या सकल देवाः तत्सुर्येषां न संयुगे शुम्भादीनां कथं तेषां श्रीप्रयाससि सम्मुखं साकं गच्छमयैवोक्ता पार्श्वं शुम्भयोः तेषा कर्षनिर्धूत वयवामागमिष्यसि देव्युवाच एवमेतत् बलि शुम्भो विशुम्भश्चापि वीर्यवान् किं करोमि प्रतिज्ञामे यदनालोचिता पुरा सत्यं गच्छ एवं चेत् यदेतत् सर्वमादृतः तदा चक्वा सुरेन्द्राय करोतु तत् ॐ जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये देव्यादूत संवादो नाम पंचमोऽध्यायः सर्वं जगदम्बार्पणमस्तु।